हाँ। अमरकोशः नामलिङ्गानुशासनं प्रथमं काण्डम् अधवारिवर्गः समुद्र तिरकूपारः पारावारः सरित्पतिः उदन्माउदधिः सिंधुस्सरस्वां सागरो नवः रत्नाकरो जलनिधिर्यादपदिः यस्य प्रभेदा क्षीरोधरवणोदस्तथा परे आपस्त्री भूमिभागादिसलिलं कमलं ग्राम् पयकीलादमृतं जीवनं भुवनं मलम् तवन्मौलगोपालपुष्करं सर्वतोमुखम् अम्बोणस्तोयपाणीरणीलक्षीराम्बुजम्भरम् मेघपुष्पं फणरसस्तिसर्वेयाप्यमं नयम् भङ्गस्तरङ्गभूमिर्वा श्रियां वीचिरधोर्मधो महत्सूल्लोलकल्लोलौ यारावत्त्वं हसां भ्रमः पृषन्ति बिन्दुपृषदा पुमांसो विभ्रुडस्त्रियां चक्रमणिपुटभेदास्युद्भ्रमाश्चिजलनिर्गमाः स्थूलं रोचश्च धीरं च प्रतीरं च दृढं त्रिषु पारावारे पराभिवाचितीरे पात्र दीपोस्त्रियामन्तरीपं यदन्तर्वारिणस्तटं तोयोथितं तत्पुरीरं सैकतं सिकटामयम् तद्वरस्तु जम्बालत्वङ्कोष्ट्रीशादकर्दमो जलोच्छ्वासाः पूपकोऽस्तु विदायकाः नाव्यं त्रिलिङ्गं नौतार्ये श्रियां नौ स्तरणिस्तरिः पुनरेकवारं महत्सोल्लोल तत्र आरभ्य पृषन्ति बिन्दुपुरता सुमांसोऽपि पृषस्त्रिया चक्राणि पुरभेदास्युभ्रमस्तरणिर्गमाः पूर्वं रोधशरीरं च शरीरं चेतनं त्रिषु पारावारे परावासतीरे पात्रं तदन्तरं दीपो स्त्रियामन्तरीपं यदन्तर्वारिणस्तटं तोयोथितं तत्पुलिनं सिकतामयं निषद्भरस्सुजम्बालपङ्को श्रीशारकर्दमौ तलोच्छ्वासः परिवाह भगस्तु विदारकाः नाभ्यं त्रिलिङ्गं नौतार्य श्रियां नौ स्तरणिस्तरिः उडुपं तु प्लवः कोलः स्रोतोऽम्बुसरणं चितः आतस्तरणपुण्यं च पुण्यं स्यात् काष्ठाम्बुवाहिनी छायान्त्रिक पोतवणिः पोतवणिः कर्णधारस्तु नाविकः नियामकाः पोतवाहाः कूपको गुणवृक्षकः औकादण्डक्षेपणी स्यात् हरित्रं केणिपातकः अभ्रिस्त्री काष्ठकुद्रालः सेकपात्रं सुसेचनं क्लीवे नावोर्धति तमुखे तिनुत्रिषु त्रिष्वागासात् प्रसन्नोच्छः हरुषोणच्छ आविलः गभीरं गम्भीरं मुत्तानं तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दशदाशदीवरौ पुनरेकवारं प्लवः कोलः स्रोतोऽम्बुसरणं स्वतः आतरस्तरणं पण्यं स्यात् द्रोणीकाष्ठाम्बुवाहिनी छायां त्रिकः पोतवणिः पोतवणिक् कर्णधारस्तु नाविकः नियामकाः पोतवाहाः कूपका गुणवृक्षकः नौकादण्डक्षेपणी स्यादरित्रं केणिपातकः अभ्रिस्त्री काष्ठकुद्दालः सेकपात्रं तु सेचनं क्लीबेर्धनार्णं क्लीबेर्धनावं नावोर्धे क्लीबेर्धनावं नावोर्धे तीतनौके तिनुत्रिषु त्रिष्वागाधः प्रसन्नाच्छः करुषोणच्छः विलः निम्नं गभीरं गम्भीरमुत्तानं तद्विपर्यये गाधमतलस्पर्शे कैवर्ते दाशधीवरौ पुनरेकवारम् उडुपं तु प्लवः कोलः स्रोतोऽम्बुसरणं स्वतः आतरस्तरपण्यं स्याद्रोणीकाष्ठाम्बुवाहिनी छायान्त्रिकः पोतवणिः कर्णधारस्तु नाविकः नियामकाः पोतवाहाः कूपको गुणवृक्षकः नौकादण्डः क्षेपणी स्यात् हरित्रं केणिपातकः अभ्रिस्त्री काष्ठकुद्दालः सेकपात्रं तु सेचनं क्लीबेर्धनामन्नावोर्धे तीतनौके तिनुत्रिषु त्रिष्वागाधात् प्रसन्नोच्छः करुषोणच्छशे आविलः निम्नं गभीरं गम्भीरमुत्तानं तद्विपर्यये
अगाधमतलस्पर्शे कैवर्ते दाशसीवरौ अत्र क्लीबे अर्धनावं नावः अर्धे अतीतनौके अतिनु त्रिषु एवं तत्र अवग्रहम् अस्ति किल अतः पुनरेकवारं वदतु उडुपं तु प्लवः कोलः स्रोतोऽम्बुसरणं स्वतः आतरस्तरवण्यं स्यात् द्रोणी काष्ठाम्बुवाहिनी सायान्त्रिकः पोतवणिकर्णधारस्तु यान्त्रिकः नास्ति तत्र सायात्रिकः सायात्रिकः हम्म पोतवणिकर्णधारस्तु नाविकः नियामकः पोतवाः कूपकुलगुणवृक्षकः नौकादण्डः क्षेपणी स्यात् हरित्रं केणिपातकः अभ्यस्त्रीका किमाचार्य वदतु वदतु अभ्यस्त्रीकाष्ठकुद्धालः सेकपातं तु शेषणं लीवेधनावन्नावोर्धे अतीतनौके तिनुत्रिषु दृष्ट्वागाधात् प्रसन्नोच्छः कलुषो नष्ट आविलः नन्नं गम्भीरम् उत्थानं तद्विपर्यये अगाधमतलस्पर्शे कैवर्ते दाशजीवरौ अस्तु समापयति वा सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु सोमवासरे मेलिष्यामः ॐ